Bhagavad Gita, Chapter 7, Text 29. Jara, Jara, Marana, Marana, Jara, Marana, Jara, Marana, Mokshaya, Mokshaya, Jara, Marana, Mokshaya, Jara, Marana, Mokshaya, Jara, Marana, Mokshaya, Mam, Mam, Ashritya, Ashritya, मामाश्रित्य मामाश्रित्य यतन्ति यतन्ति ये यतन्ति ये यतन्ति ये मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये मामाश्रित्य यतन्ति ये जरामरणमोक्षाय मामाश्रित्य यतन्ति ये जरामरणमोक्षाय मामाश्रित्य यतन्ति ये जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः तद्विदुः ते ब्रह्म तद्विदुः ते ब्रह्म तद्विदुः कृत्स्नं कृत्स्नं ते ब्रह्म तद्विदुः कृत्स्नं ते ब्रह्म तद्विदुः कृत्स्नं ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मम् अध्यात्मं कर्म कर्म अध्यात्मं कर्म चाखिलं चाखिलम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् अध्यात्मं कर्म चाखिलम् ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम्। हरे कृष्ण।